त्रयोविंशः सर्गः राक्षसी प्ररोचनम् इत्युक्त्वा मैथिलीं राजा रावणशत्रु रावणः संदिश्य च ततः सर्वा राक्षसीर्निर्जगामः निष्क्रान्ते राक्षसेन्द्रे तु पुनरन्तःपुरं गते राक्षस्यो भीमरूपास्ताः सीतां समभिदुद्रुः ततः सीतामुपागम्य राक्षस्य क्रोधमूर्छिताः परं परुषया वाच वैदेहीमिदमब्रुवन् पौलस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वं सीतेन बहुमन्यसे ततस्वेकजटा नाम राक्षसी वाक्यमब्रवीत् आमन्त्य क्रोधतां राक्षी सीतां करतलोदरीं प्रजापतीनां षण्णां तु चतुर्थो यः प्रजापतिः मानसो ब्रह्मणपुत्रः पुलस्त्य इति विश्रुतः पुलस्त्यस्य तु तेजस्वी महर्षिमानसस्सुतः नाम्ना स विश्रवा नाम प्रजापतिसमप्रभः तस्य पुत्रो विशालाक्षी रावणशत्रुरावणः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि मयोक्तं चारु सर्वाङ्गी वाक्यं किं नानुमन्यसे ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत् विवर्त्य नयने कोपान् मार्जारसदृशे क्षणा येन देवास्त्रयस्त्रिंशत् देवराजश्च निर्जिताः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि ततस्तु प्रघसा नाम राक्षसी क्रोधमूर्छिता भर्त्सयन्ती तदा घोरम् इदं वचनमब्रवीत् वीर्योत्सिक्तस्य शूरस्य सङ्ग्रामेष्वनिवर्तिनः बलिनो वीर्ययुक्तस्य भार्यात्वं किं न लिप्सेसे प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः सर्वासां च महाभागां त्वामुपैष्यति रावणः समृद्धं स्त्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरं समुत्सृज्य त्वाम् उपैष्यति रावणः अन्यात् विकटा नाम राक्षसी वाक्यमब्रवीत् असकृद्देवता युद्धे नागगन्धर्वदानवाः निर्जिताः समरे येन स ते पार्श्वम् उपागतः तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमद्य राक्षसेन्द्रस्य भार्या त्वं नेच्छसे धमे ततस्तु दुर्मुखी नाम राक्षसी वाक्यमब्रवीत् यस्य सूर्यो न तपति भीतो यस्य च मारुतः न वाति चासि तापाङ्गी किं त्वं तस्य न तिष्ठसि पुष्पवृष्टिं च तरवो मुमुचुर्यस्य वै भयात् शैलाश्च सुभ्रू पानीयं जलदाश्च यदेच्छति तस्य नैरृतराजस्य राजराजस्य भामिनी किं त्वं न कुरुषे बुद्धिं भार्यार्थे रावणस्य हि साधुते तत्त्वतो देवी कथितं साधु भामिनी गृहाण सुस्मिते वाक्यम् अन्यथा न भविष्यसि इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे राक्षसी प्ररोचनं नाम त्रयोविंशः सर्गः।